च मे चमसा च मे ग्रहणा च मे स्वर्वं च मां उपरामाच्च मे समुद्रमसा च मे वैज्ञानि च मे उपपु च माधवनीया च मग्निन्द्रा च मे मित्राणां च मे गृहा च मे सदा च मे पुरासा च मे वचसा च मे उपसा च मे स्वगाकाराश्च मे ॐ अग्निच्च मे कर्माच्च मे अर्काच्च मे सूर्याच्च मे प्राणाच्च मे स्वमेधे च मे परे च मे दितिच्च मे दितिच्च मे दौच्च मे शक्वरे रजश्च मे रसाच मे रसाच मे तुर्यवाच मे तुर्यबीज मे षष्ठवाच मे अष्टमी च मे वृक्षाच मे वसाच मे ऋतवश्च मे भाच मे नट्वाचमादेनुच्च माम् आयुर्यज्ञानकल्पतां प्राणो यज्ञानकल्पताम् अपानो यज्ञानकल्पतां ध्यानो यज्ञानकल्पतां चक्षुर्यज्ञानकल्पतां यो यज्ञानकल्पताम्। ॐ नमः शिवाय। एक च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे दशा च मे पञ्चदशा च मे सप्तदशा च मे एकाविंशतिश्च मे त्रयोविंशतिश्च मे षट्विंशतिश्च मे सप्ताविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुर्दशश्च मे अष्टादश मे द्वादशा च मे षोडशा च मे विंशतिश्च मे चतुर्विंशतिश्च मे षड्विंशतिश्च मे द्वात्रिंशश्च मे षड्विंशतिश्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे प्रसवच्च पितश्च कृतश्च स्वच्च मूर्धाच्च पत्न्याच्च अन्यायनश्च अन्याच्च गुणाच्च गुणाधिपत्याम्।